नमश्चण्डिकायै देव्युवाच येभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलाम्बाधां शमयिष्याम्यसंशयम् मधुकैटभनाशञ्च महिषा सुरघातनम् कीर्तयिष्यन्ति एतद्वद्वधं शुम्भनिशुम्भयो अष्टम्याम च चतुर्दश्याम नवम्याम च एकचेतसः शिरोष्यन्ति च एवये भक्त्या मम महात्म्यम उत्तमम् नतेषां तुस्कृतं किञ्चि दुष्कृतो स्थाना भविष्यति न दारिद्र्यं न चे वैष्टव्योजनं शत्रुभ्यो न भयम् तस्य तस्यतो वानराजतः नशस्त्रान रतो योघात कदाचित् सम्भविष्यति तस्मान ममै पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं सस्त्ययनं महत् उपसर्गानुशेषां स्तो महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम यत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतन्माहात्म्यमुच्चार्यं श्राव्यमेव च जानता जानतापूजा यथा प्रतीक्षिष्याम्य प्रीत्या प्रीतिया वुनिहोम तथा शरत् महापूजा क्रियते या चर्षि तस् ममत्म्यम श्रुवा भक्ति सन्व सवाधा मुक्त धन धान्य सन्व मनुष्यो मसादे न संशय श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धे शुजायते निर्भयः पुमान् रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसा माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा तु स्वप्नदर्शने ग्रहपीडासु चोग्रासो माहात्म्यं शृणुयान् मम उपसर्गाः श्रमं यान्ति ग्रहपीडाश्च दारुणा दुःस्वप्नञ्चभिर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकम् सङ्घातभेदे चन्द्रणां मैत्रीकरणमुत्तमं दुर्वृत्तानामशेषाणां वरहानिकरं परं रक्षो भूतपिशाचानां पठना सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्तु शुभां वतिम् अरण्ये प्रान्तरे वा दावाग्निपरिवारितः दस्युभिर्वावृतशून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञाक्रुद्धेन चाज्ञप्तो बुद्ध्यो बन्धगतोऽपि वा आघूर्णितो वा बातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन्मैतच्चरितं नरमुच्चेत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं ममा ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यताम् सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवानिरातङ्काः स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसके तस्मिन्महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपा जगतः परिपालनम् तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टारुद्धिं प्रयच्छति व्याप्तं तयैतत्सकलं ब्रह्माण्डं मनुजेश्वर महादेव्या महाकाली महामारीस्वरूपया सैवकाले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैवकाले सनातनी भवकालेन्दृणां सैवा लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्गन्धा धूपादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभा स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्मन्तरे श्रीदेव्याश्चरितमाहात्म्ये भगवती वाक्यं न मद्वादशः श्रीजगदम्बार्पणमस्तु